यमसीमहि पशूनां रूपमन्नस्य मयि श्रेश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं रत्नमालिनीम् आपस्रजन्तः स्निग्धानि चिक्लीतव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां यः करिणी यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वात् पुरुषानहम् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। मङ्गलनीराजनदीपं सन्दर्शयामि। मानोगुंसे जातवेदो कामश्वं पुरुषं जगत् अभिभ्रदज्ञागहि श्रिया मा परिपादय।